श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतः तदितराणि तृणाय मेने स्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। अस्मद्गुरुभ्यो नमः, अस्मत्परमगुरुभ्यो नमः, अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रीमद्गीताभाष्ये पंचमः अध्यायः, तत्र प्रथमः श्लोकः। पंचमोऽयं कर्मसन्न्यासयोगः। इतः प्राक्तने चतुर्थे अध्याये ज्ञानकर्मसन्न्यासयोगः भगवता श्रीकृष्णेन अर्जुनं निमित्तं कृत्वा उपदेशमकरोत्। इदानीं यद्यपि कर्मसन्न्यासः तत्र उपपादितः, विशेषतः कर्मणि ज्ञानाकारः कीदृशः इत्यपि सोदाहरणं समुपपादितमासीत्। इदानीं कर्मसन्न्यासक्रममेव विशेषतः उपदर्शयति। तदपि अर्जुनस्य अस्य नरस्वरूपस्य पृच्छाम् अनुसृत्य। तदत्र भगवद्भाष्यकाराः अस्य अध्यायस्य उपोद्घातं समुपदर्शयन्ति। चतुर्थे अध्याये कर्मयोगस्य ज्ञानाकारतापूर्वकस्वरूपभेदो ज्ञानांशस्य च प्राधान्यम् उक्तम्। ज्ञानयोगाधिकारिणः अपि कर्मयोगस्य अन्तर्गतात्मज्ञानत्वात्, अप्रमादत्वात्, सुकरत्वात्, तृतीये सुकरनिरपेक्षत्वात्, ज्यायस्त्वं तृतीये एव उक्तम्। इदानीं कर्मयोगस्य आत्मप्राप्तिसाधनत्वे ज्ञाननिष्ठायाः शैघ्र्यात् कर्मयोगान्तर्गत अकर्तृत्वानुसन्धानप्रकारञ्च प्रतिपाद्य तन्मूलं ज्ञानं परिशोध्यते। प्राक्तने अध्याये कर्मयोगस्य वैशिष्ट्यं, तत्रापि ज्ञानाकारत्वं, ज्ञानाकारत्व आधारेणैव कर्मयोगस्य स्वरूपं निर्धारितं भवति। अतः कर्मयोगः ज्ञानाकारेणैव विशिष्यते इति तत्स्वरूपभेदः उपपादितः। तत्रापि ज्ञानांशस्य प्राधान्यं। कर्मयोगे ज्ञानांशः एव प्रधानः। ज्ञानांशस्य प्राधान्यं यदि च अधिगच्छति तदानीमेव
कर्मयोगः यथार्थफलाय कल्पते, अतः तत्प्राधान्यं तृतीये अध्याये उपपादितम्। कोऽयं ज्ञानाकारः कर्तृत्व अकर्तृत्वानुसन्धानम् एवञ्च फलाभिसन्धिराहित्यम्, तदुभयम् अत्यन्तं प्रधानम्। कर्मयोगः कार्यः, कर्मणि योगः प्रत्येकस्य भवेत्। कर्म अपि अधिकारी स्वोचितं स्ववर्णोचितं स्व आश्रमोचितं स्वदायित्व अनुगुणञ्च निखिलं कुर्यादेव। तादृशे कर्मणि योगः अपि अस्य पूर्णरूपेण भवेत्। सः तत्कर्म तदानीमेव योगस्वरूपः भवति यदा च ज्ञानाकारः तस्य कर्मणः भवति। नाम सर्वत्रापि कर्मणि क्रियमाणे अकर्तृत्व अनुसन्धानं भवति। अहं न करोमि इत्याकारकः एव भावः भवेत्। स्वस्य कर्तृत्वं तत्रैव अनुसन्धितं भवति यत्र कर्मणः फले अपेक्षा भवति। अतः अकर्तृत्व अनुसन्धानमपि फल अनुसन्धान आधारेण भवति। अतः फले अभिसन्धिः ईषदपि न भवेत्। स च ज्ञानांशः पूर्णरूपेण फलाभिसन्धिराहित्ये नैर्भर्यं भवेत्। एतादृशः ज्ञानांशः स च ज्ञानांशः परमप्रधानः इत्याकारकः अंशः अपि तत्र तृतीये एव अध्याये उपपादितम्। किञ्च कर्मयोगः ज्ञानाधिकारिणः अपि अंतर्गतज्ञानत्वात्। यः ज्ञानाधिकारी तेनापि कर्मयोगः अनिवार्यरूपेण कार्यः एव। अनिवार्यरूपेण ज्ञानाधिकारी अपि कर्म अनुतिष्ठति। तत्र अंतर्गतज्ञानत्वात् कर्म सुकरं भवति, कर्म अप्रमादं भवति। अंतर्गतज्ञानता यत्र कर्मणि न भवति तत्र प्रमादः अपि अधिको भवति। अंतर्गतज्ञानत्वम् आयाति चेत् प्रमादो न भवति। यत्र प्रमादः नास्ति सः सुकरः। सुकरः एव कर्मविशेषः अप्रमादस्वरूपः भवति। अतः सुकरत्वं तत्रैव संभवति यत्र अपेक्षा नास्ति। अतः स्पष्टयन्ति कर्मयोगस्य अप्रमादत्वात् सुकरत्वात् निरपेक्षत्वाच्च। कदा अंतर्गतज्ञानत्वादेव हेतोः तत् निरपेक्षम् अप्रमादम् एवं सुकरञ्च भवति। तादृशस्य कर्मयोगस्यैव ज्यायस्त्वं नाम ज्येष्ठता श्रेष्ठता च भवति। निरपेक्षः अप्रमादः सुकरः कर्मयोगः ज्यायान्। अतः अंतर्गतज्ञानस्वरूपः एव कर्मयोगः भवेत्। नाम फलाभिसन्धिरहितः अकर्तृत्वानुसन्धानपूर्वकः एव भवेत्। तदानीमेव निरपेक्षत्वादित्रिकं सम्भवति। तदाधारेणैव तस्य कर्मयोगस्य
ज्यायस्त्वञ्च सिद्ध्यति श्रैष्ठ्यञ्च सिद्ध्यति इति च तत्रैव तृतीये अध्याये उक्तम्। इदानीं कर्मयोगस्य आत्मप्राप्ति साधनत्वे ज्ञाननिष्ठायाः शैघ्र्यात् कर्मयोगः आत्मप्राप्ति साधनः भवति, नाम मोक्षाय कल्पते, नाम परमपुरुषार्थाय भवति। कदा भवति परमपुरुषार्थाय? यदा च ज्ञानाकारः तत्र अनुसन्धितः भवति तदानीमेव। किञ्च इदं कर्म इत्याकारकं नित्यनैमित्तिकप्रायश्चित्तादिकं निखिलमपि कर्म आत्मप्राप्तिसाधनं तदानीमेव भवति तत्र ज्ञाननिष्ठा जायते चेत्। ज्ञाननिष्ठा नास्ति चेदपि कर्म आत्मप्राप्तिसाधनं भवति, परन्तु तत्र वेगः न भवति, शीघ्रता न भवति। शीघ्रता तदानीमेव सम्भवति यदा च कर्मणि ज्ञानाकारः अनुसन्धितः भवति। अतः स्पष्टयन्ति ज्ञाननिष्ठायाः शैघ्र्यात् कर्मयोगान्तर्गत अकर्तृत्वानुसन्धानप्रकारं प्रतिपाद्य। कर्मयोगे अकर्तृत्वानुसन्धानं भवति चेत् शीघ्रता अपि भवति, कर्तृत्व अनुसन्धानं भवति चेत् फले अभिसन्धिः भवति चेत् कर्मयोगः वेगमपि न प्राप्नोति, शीघ्रमपि न भवितुमर्हति। अतः बहवः कर्मयोगिनः यद्यपि कर्म कुर्वन्ति परन्तु मन्दप्रवृत्तयः भवन्ति। स्वकीये नित्यनैमित्तिकादिकर्मणि न केवलं तावदेव जीवनौपयिकसामान्यकर्मण्यपि वेगादिकं न भवति, शीघ्रता न भवति। यतोहि तत्र ज्ञाननिष्ठा नास्ति, नाम अकर्तृत्वानुसन्धानम् आहोस्वित् तत्र फलाभिसन्धिराहित्यं न भवति, फलाभिसन्धिरहिततायाः अनुसन्धानं न भवति। फलमुद्दिश्यैव कुर्वन्ति, अतः मन्दगतयः भवन्ति। अहं करोमि, अहमेव सर्वं करोमि इत्येवं रीत्या सर्वत्रापि स्वस्यैव उपस्थितिं कामयन्तः, स्वयमेव कुर्यादित्येवं रूपेण चिन्तयन्तः प्रवृत्ताः भवन्ति। अतः तस्मिन् कर्मणि वेगः न भवति, शीघ्रता न भवति, कर्तृत्वानुसन्धानस्य सत्त्वात्। अहमेव कुर्याम्, अहमेव प्रवृत्तो भवेयम्, मदर्थमेव सर्वेपि कुर्युः इत्येवं रूपेण तत्र कर्तृत्व अनुसन्धानं फलानुसन्धान आधारेण स्वार्थ परिकल्पितं स्वार्थ जटिलञ्च भवति। अतः वेगः एव न भवति। सामान्यरूपेण नित्यकर्मणि अपि भगवत्पूजादिषु मानसी पूजादिकं नाम आत्माराधनादिकं नाम मानसयागादिकम् अपि वेगेन कर्तुं न प्रभवन्ति। यद्यपि मनोकल्पितमाराधनं भगवतः सः अनुसन्धानपूर्वकं कुर्यात्, तदपि वेगेन कर्तुं न प्रभवति। यतोहि मनसा अपि प्रत्येकस्मिन्नपि आराधने स्वस्यैव उपस्थितिं फलानुसन्धानपूर्वकं कुर्वन्तः, स्वस्यैव कर्तृत्वमपि अनुसन्धानं कुर्वन्तः भवन्ति। अतः तदपि कर्तुं न प्रभवन्ति।
अतः शीघ्रता एव न भवति। शैघ्र्यम् इत्याकारकं तदानीमेव समुपकल्पितं भवति यदा च तत्र कर्मणि ज्ञानाकारः स्पष्टः भवति, अनुसन्धानपुरस्सरः भवति। अतः ज्ञानाकारः अत्यन्तं प्रधानः। तत्प्राधान्यञ्च तृतीये अध्याये एव उपपादितं। तत्प्राधान्यम् अनेनापि स्पष्टं भवति। यतोहि कर्मयोगः शीघ्रः अपि भवेत्। नाम समये समये यत् कर्तव्यं तत् कार्यमेव। सर्वदा विलम्बः न हि योग्यः। प्रायश्चित्तादिकमस्ति खलु, विद्यमानत्वात् विलम्बेन करोमि चेदपि क्लेशो न अस्ति इति विलम्बः एव स्वभावः भवति तेषां कृते। सः योग्यः नास्ति। नाम प्रातराराधनमिति चेत् तत् समये एव भवेत्, प्रातः सन्ध्या इति चेत् तदपि समये एव भवेत्, कोणसमये एव मध्याह्नसमये एव माध्याह्निकं भवेत्। किञ्चिदितस्ततः तत् अस्मदधीनमपि नास्ति। मुहूर्तादिकं तत्सर्वं समयादिकं कथं वर्तते इत्यत्र एकाग्ररूपेण अधिकं विचिन्तनं कुर्मः चेदपि कदाचित् इतस्ततः भवत्येव। तादृशप्रमादेन यदा कदाचित् विलम्बो भवति तद्विलम्बादिकं यद्वर्तते तत् प्रायश्चित्तेन दूरीकृतं भवति। उद्देशपूर्वकमेव विलम्बेन कृत्वा उद्देशपूर्वकमेव अति समयात्ययादिकं कृत्वा अनन्तरम् अर्घ्यप्रदानादिकं क्रियते चेत् प्रायश्चित्तार्घ्यं दत्तं खलु इत्येवं रूपेण चिन्तयामः चेत् तत् योग्यं नास्ति। अतः यद्यद् यदा यदा कार्यं तत् तत् तदानीमेव कर्तव्यं। तदर्थं कर्मयोगे शीघ्रता भवेत्। तत् शीघ्रता तदानीमेव समायाति यदा च कर्मणि ज्ञानाकारः ज्ञानविशेषः अनुसन्धितः भवति। नाम अकर्तृत्व अनुसन्धानं भवति, एवं फलाभिसन्धिराहित्यञ्च भवति इत्यर्थः। राहित्यञ्च अनुसन्धितं भवति इत्यर्थः। अतः स्पष्टयन्ति ज्ञाननिष्ठायाः शैघ्र्यात् कर्मयोगान्तर्गत अकर्तृत्वानुसन्धानप्रकारं प्रतिपाद्य कर्मयोगान्तर्गत अकर्तृत्वानुसन्धानं तदत्यन्तं प्रधानं। तदानीम् अकर्तृत्वानुसन्धानेन एव कर्मणः ज्ञानाकारः निश्चितो भवति। अतः अकर्तृत्वानुसन्धानेनैव तज्ज्ञानं परिशुद्धं भवति। अन्यथा तज्ज्ञानमपि स्वार्थकबलितं सत् अशुद्धमेव भवति इत्यर्थः। ज्ञाने अशुद्धिः चेत् तर्हि कर्मणि अपि पवित्रता न भवति। अतः तदेव पवित्रं कर्म यस्मिन् कर्मणि ज्ञानाकारः पूर्णरूपेण अनुसन्धितो भवति। ज्ञानमेव तदानीमेव प्रधानम् इत्याकारकमपि निश्चितं भवति इत्यर्थः। अतः तन्मूलं ज्ञानं परिशोध्यते अस्मिन् पञ्चमे अध्याये। नाम अकर्तृत्वानुसन्धानप्रकारः कर्मयोगस्य ज्ञाननिष्ठायाः शैघ्र्यात् उपपाद्यते इत्यर्थः। तदत्र अर्जुनः पृच्छति, तत्प्रश्नानुरोधेनैव अयं विषयः अत्र समुपपाद्यमानः भवति। अतः तदर्जुनस्य वचनं सन्न्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छेययेतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। हे कृष्ण, तृतीये चतुर्थे च सर्वत्रापि कर्मयोगः उपपादितः। कर्मयोगस्य
ज्ञानाकारः अपि उपपादितः तस्य ज्ञानांशस्य प्राधान्यमपि उक्तं तथापि कर्म कर्तव्यम् इत्येवं रूपेण उपपाद्यते कृतं कर्म फलाय अपि न भवेत् कर्म तु फलमुद्दिश्यैव क्रियते सर्वत्रापि कश्चिदपि कदापि कर्म विना तु स्थातुमेव न शक्नोति करोत्येव करोति चेत् उद्देशपूर्वकमेव भवति तथापि तत् कर्म योग्यं नास्ति तत्र कर्मणि गुणः नास्ति तस्मिन्नेव कर्मणि गुणविशेषः आहितो भवति यत्र ज्ञानांशः प्रधानरूपेण राजते इत्यादिकञ्च भवता प्रोक्तं परन्तु एतयोर्मध्ये कः श्रेयः किं ज्ञानयोगः श्रेयः किं कर्मयोगः श्रेयः अथवा कर्मणां संन्यासः श्रेयः कर्मणां संन्यासः चेत् कर्मत्यागः एवञ्च कर्म कर्तव्यम् इत्येवं रूपेण कर्मणः योगः अपि उच्यते एकत्र कर्मयोगस्य प्रशंसा अपरत्र कर्म त्यागो यो वर्तते तस्य प्रशंसा तर्हि अनयोर्मध्ये श्रेयस्त्वं कस्य कथमहं जानीयाम् एतयोः एकं मत्कृते ब्रूहि किं कर्म संन्यासमहं करोमि अथवा कर्मयोगं करोमि कर्म अनुतिष्ठामि इति सः अर्जुनः पुनरपि तदीय उपदेशेन संशयग्रस्तः सन्नेव पृच्छति तन्मे सुनिश्चितं ब्रूहि यद्यपि कर्मयोगः प्रधानः ज्ञानाकारः तत्र प्रधानः इत्येवं रूपेणापि भवदुपदेशेन भाति तद्विषये मत्कृतेपि भावः अपि अस्ति परन्तु निर्णयं कर्तुं तु अहं न शक्नोमि अतः निर्णयं कर्तुं मत्कृते ब्रूहि प्रधानोऽयं कर्मयोगः ज्ञानाधारेण इत्याकारकः अंशः तु आपाततः त्वदुपदेशेन स्फुटो भवति तथापि निर्णयं कर्तुम् अहम् इदानीं शक्तः नास्मि अतः तत् मे सुनिश्चितं ब्रूहि एतयोः एकं मे सुनिश्चितं ब्रूहि इदमेव श्रेष्ठम् एतदेव कुरुष्व तत्र कारणं तु इदम् इत्येवं रूपेण स्पष्टया इति पृच्छति अत्र श्री अर्जुनः तदत्र भाष्यं कर्मणां संन्यासं ज्ञानयोगं पुनः कर्मयोगं च शंससि कर्मणां संन्यासः तस्य प्रशंसा कर्मणां संन्यासः इति चेत् कर्मत्यागः नाम कर्मत्यागरूपः कः ज्ञानयोगः अतः ज्ञानयोगस्य प्रशंसा एकत्र भवति एकत्र तु कर्मयोगस्य प्रशंसा भवति तदेव योग्यम् इत्येवं रूपेण एतदुक्तं भवति द्वितीये अध्याये सांख्ययोगे ज्ञानयोगे मुमुक्षोः प्रथमं कर्मयोग एव कार्यः कर्मयोगेन मृदितान्तःकरणकषायस्य ज्ञानयोगेन आत्मदर्शनं कार्यम् इति प्रतिपाद्य पुनस्तृतीयचतुर्थयोगो दशामापन्नस्यापि कर्मनिष्ठा एव ज्यायसी सा एव ज्ञाननिष्ठा निरपेक्षा आत्मप्राप्त्येकसाधनम् इति कर्मनिष्ठां प्रशंससि तत्र एतयोः ज्ञानयोग कर्मयोगयोः आत्मप्राप्तिसाधनभावे यदेकं सौकर्यात् शैघ्र्याच्च श्रेयः श्रेष्ठम् इति सुनिश्चितम्
तत् मे ब्रूहि। आचार्याः अर्जुनस्य भावं स्पष्टयन्ति अस्मत्कृते। मुमुक्षोः प्रथमं कर्मयोगः एव कार्यः इति द्वितीये अध्याये भणितम्। कर्मयोगः मुमुक्षुणा कार्यः। नित्यनैमित्तिक प्रायश्चित्तादिकं निखिलमपि कर्मादिकं मोक्तुं योऽयम् उत्सुकः प्रवृत्तः तेन कार्यः। यदा च कर्मयोगः क्रियते, कर्म अनुतिष्ठति, तदानीम् अन्तःकरणं सम्पूर्णरूपेण मर्दितं भवति, संस्कृतं भवति। अन्तःकरणसंस्कारं विना एषः ध्यानादिषु ज्ञानयोगादिषु प्रवृत्तः एव भवितुं नार्हति। यावता अन्तःकरणं शुद्धं न तावता क्षणाभ्यन्तरं निमेषाभ्यन्तरमपि ध्यानं कर्तुं न प्रभवति। अन्तःकरणं संस्कृतं मृदितं तदानीं मन्दं मन्दम् अभ्यासेन स्वीयं ध्यानम् उपासनं परमपुरुष अनुसन्धानं वर्धयितुमर्हति। क्रमेण निरन्तरं तैलधारावत् तदीयं ध्यानं कर्तुं प्रभवति। अतः अन्तःकरणनैर्मल्यं तत्र सर्वत्र प्रधानम्। अन्तःकरणं कृतकर्मणा एव निर्मलं भवति, मलरहितं भवति, नाम शुद्धं भवति इत्यर्थः। ज्ञानयोगाय अर्हं तदानीमेव भवति। आत्मा ज्ञानस्वरूपः परमात्मानं तदानीमेव अनुसन्धातुम् अर्हति यदा च स्वीयेन अन्तःकरणेन अन्तरिन्द्रियेण मनसा तस्य अनुसन्धानं कर्तुं प्रभवति। तदनुसन्धानं कर्तुं तदानीमेव इदम् अन्तःकरणं साधनं योग्यं भवति यदा च अन्तःकरणं संस्कृतं भवति, संस्कारयुक्तं भवति, अभ्यस्तं भवति। नाम ध्यानादिकरणेषु स्पष्टप्रतिपत्तिपूर्वक अनुसन्धानकरणे प्रशिक्षितं भवति इत्यर्थः। शिक्षणं तु तत्कृते एव शक्यं यः स्वीयं दोषादिकम् अपाकर्तुं सिद्धः वर्तते। स्वयं स्वदोषादिकं दूरीकर्तुं सिद्धः एव नास्ति, सः प्रशिक्षणाय अपि अर्हः न भवति, अध्ययनाय अपि अर्हः न भवति। प्रशिक्षणाय अध्ययनाय एव अर्हः नास्ति चेत् सः कथं वा उपासकः भवितुमर्हति? सर्वथा न। अतः अन्तःकरणं मर्दितं भूत्वा स्पष्टरूपेण ध्यान उपासनादिषु प्रवृत्तं भवितुं योग्यतां प्राप्नोति। अतः अन्तःकरणमृदितकषायः एव एषः उपासकः आत्मदर्शनं कर्तुं शक्तो भवति। अन्तःकरणमृदितकषायः न भवति चेत् आत्मदर्शनाय योग्यः एव न भवति। अतः अन्तःकरणमृदितकषायः एव ज्ञानयोगेन आत्मदर्शनं कर्तुं प्रभवति। अन्यथा ज्ञानयोगः अपि फलाय न भवति, दर्शनाय आत्मदर्शनाय योग्यो न भवति इति प्रतिपाद्य पुनस्तृतीयचतुर्थयोः ज्ञानयोगः प्रधानः। ज्ञानयोग अधिकारदशायामपि कर्मयोगः कार्यः, कर्मनिष्ठा एव कार्यः। ज्ञानयोगाधिकारिणः अपि कर्मणि निष्ठा भवेत्। ज्ञानयोगाधिकारिणः अपि अधिकारिणः
कर्मणि पूर्णरूपेण निष्ठाविशेषः अस्ति चेत् स एव ज्ञायान्। अहं ज्ञानयोगी इति कृत्वा कर्म त्यागं करोति चेत् सः न ज्ञायान्। यतोहि अन्तःकरणं मर्दनम् इत्याकारकं संस्कारः इत्याकारकः निरन्तरप्रक्रियाविशेषः। नाम यावता देहवियोगो न भवति तावता तस्मिन् कर्मयोगे निष्ठाविशेषः भवेदेव। अतः स्पष्टयति। ज्ञानयोग अधिकारदशायाम् आपन्नस्य अपि कर्मनिष्ठा एव ज्ञायसी। सा एव नाम कर्मनिष्ठा एव ज्ञाननिष्ठा निरपेक्षा आत्मप्राप्त्यैकसाधनम्। सा कर्मनिष्ठा एव ज्ञाननिष्ठा निरपेक्षा, कर्मनिष्ठा एव ज्ञाननिष्ठाम् अनवलम्ब्य अपि किं भवति? आत्मप्राप्तौ साधनं भवति। नाम ज्ञानाकारेण संप्लावितः कर्मयोगः इत्याकारकः एव मोक्षसाधनं भवति, आत्म अवलोकन साधनं भवति, परमपुरुष साक्षात्कार साधनं भवति इति कर्मनिष्ठामपि तत्र प्रशंसां करोति। ज्ञाननिष्ठा निरपेक्षा एव कर्मनिष्ठा विशेषः आत्मावलोकन साधनं भवति। अतः कर्मयोगः अपि श्रेष्ठः इत्येवं रूपेण उपपादितः। एकत्र ज्ञानयोगस्य ध्यायस्त्वम् उपपादितम्, अपरत्र कर्मयोगस्य ध्यायस्त्वम् उपपादितम्। अनयोर्मध्ये कः मार्गः मया आश्रयणीयः? तत्र एतयोः ज्ञानयोग कर्मयोगयोः आत्मप्राप्ति साधन भावे आत्मप्राप्तौ साधनं भवति इत्याकारके अंशे यदेकं तत् मे ब्रूहि। किमर्थं? सौकर्यात्। यत् एकम् इत्येवं रूपेण वदति तदानीम् अहं तदनुष्ठातुं सौविध्यं प्राप्नोमि। अन्यथा मत्कृते एव शङ्का पङ्क अलङ्कृतत्वात् पूर्णरूपेण सर्वत्रापि श्रद्धाविशेषः एव अपगच्छति, निष्ठा तु सर्वथापि नायाति। अतः सौकर्यात् शीघ्राच्च तत्र कारणद्वयम्। एकं सौविध्यं भवति, सौविध्यमागतं चेत् शीघ्रतापि आयाति, अन्यथा कर्मणि शीघ्रतापि न भवति। अतः एकं श्रेष्ठं सुनिश्चितं कृत्वा तत् मे ब्रूहि, मत्कृते उपदेशं कुरुष्व इति प्रार्थनां करोति। संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि, यच्छेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। अग्रे श्रीभगवानुवाच इति।